श्रीभीष्म उवाच इति मतिरूपकल्पिता वितृष्णा भगवति सा ततपुङ्गवे विभुम्नि स्वसुखमुपगते क्वचित् विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाह त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं रविजयसखेरतिरस्तु मे न वद्या युदितुर्गरजो विधुं रविश्वककचरुतास्त्रमवार्यलङ्कृतासे मम निशितशरीरे विविद्यमाना क्वचिद्विलसत्कवचेस्तु कृष्णात्मा शपथि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य श्रुतवति परसैनिकायुरक्ष्णा हृतवति पार्थसखेरतिर्ममास्तु व्यवहितपृतनामुखं निरीक्ष्य स्वजनमुदद्विमुखस्य दोषबुद्ध्या कुमति महरदात्मविद्ययाय सर अणारति परमस्य तस्य निस्तु स्वनिगमपहाय मत्प्रतिज्ञामृतमधिकरतो मम प्लुतो रथस्थः धृतरथचरणोऽभियाचलद्गुरुहरिवहन्तमिमं गतुत्तरीयः सितविशिखहतो विशीर्णदंसा क्षतजपरिप्रदादतायिनो मे प्रसभमविव विससारै मत्पदार्थः स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथमुकुटुम्बात्तपुत्रेरुता हयरश्मिभितस्त्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोर्यम्य निरीक्ष्य हतागता स्वरूपं ललितगतिविलासवल्कुहास प्रणयनिरीक्षणकल्पितोरुमानः कृतमनो कृतवत्य उन्मदान्धा प्रकृतिमगन्किरयस्य गोपभद्वा मुनिगणान् नृपवर्य सङ्कुलेन्द्र सदसि युधिष्ठिर राजसूय येषाम् अरिहणमुपपेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा तमीममह मजं शरीरभाजां हृदिर्धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकदार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः। श्रुत उवाच कृष्ण एवं भगवति मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य स्वन्तश्वास उपारमत।